नाभ्या आसीदन्तरिक्षगुं शिष्णोर्द्यौः समवर्तत पद्व्यां भूमृतिसह श्रोत्रा तथा लोकान् अकल्पयन् अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वतीं देवी पिता देवो महेश्वरा बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयां नैवेद्यं नैवेद्यामि नैवेद्यान्ते पञ्चवारेण जलम्। ॐ प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, उदानाय स्वाहा। मध्ये मध्ये जलं समर्पयामि जलान्ते ऋतुफलम्। ॐ मा जाः फलनीर्जा अफला अभुग्वा जाश्च भुग्विणीः बृहस्पतिस्तास्तानो मुञ्चन्त्वग्हसः। ऋतुफलं समर्पयामि ऋतुफलान्ते ताम्बूलवीटिकायाम्। ॐ मा यत्पुरुषेण हविखा देवाज्यमतन्वत वसन्तोऽस्यासीदाज्यं ग्रेग्मैद्मः सरथभिः। ऋतुफलं समर्पयामि ऋतुफलान्ते ताम्बूलवीटिकायां समर्पयामि ताम्बूलवीटिकायान्ते द्रव्यदक्षिणायाम्। ॐ मा हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीता सदाधारवृद्धिवेन्द्यामुते मां कस्मै देवाय हविखा विधेम। द्रव्यदक्षिणायां समर्पयामि दक्षिणायान्ते करोत्वर्तनम्। ॐ मा।